न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। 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 न रूपमस्येह तथोपलभ्यते। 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 नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। अश्वत्थमेनं सुविरूढमूलम्। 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 असङ्गशस्त्रेण दृढेन छित्त्वा। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा।